पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे दुर्वादिध्वान्तरवे वैष्णवेन्दीवरेन्दवे श्रीराघवेन्द्रगुरवे नमोऽत्यन्तदयालवे श्रीराघवेन्द्रमङ्गलाष्टकं श्रीगुरुभ्यो नमः हरि ओं श्रीमद्रामपदारविन्दमधुपः श्रीमद्वंशाधिपः सत्शिष्योडुगणोढुपः शीतजगद्गीर्वाणसत्पादपः अत्यर्थं मनसा कृताच्युतजप पापान्धकारातपः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवं मङ्गलम् कर्मन्देन्द्र सुधीन्द्र सद्गुरुकराम्भोजोद्भवः सन्ततं प्राजध्यानवशीकृता किल जगद्वास्तव्यलक्ष्मीधवः सच्चास्त्रातिविदूषका किल मृषावाधीव कण्ठीरवः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवं मङ्गलम् सालङ्कारककाव्यनाटककला काणादपातञ्जल त्रय्यस्मती जैमिनीय कविता सङ्गीतपारङ्गतः विप्रक्षत्रविडङ्घ्रिघातमुखराजेक प्रजासेवितः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवं मङ्गलम् रङ्गोत्तुङ्गतरङ्गमङ्गलकरशी तुङ्गभद्रातट प्रत्यस्त्वदियपुङ्गवालयलसन्मन्त्रालयाख्ये पुरे नव्येन्द्रोफलनीलभव्यकरसद्वृन्दावनान्तर्गतः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवं मङ्गलम् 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 विद्वद्राजशिरः किरीटखचितनर्घ्योरुरत्नप्रभा रागा गौगः पादुकाद्वयचरः पद्माक्षमालाधरः भास्वद्दण्डकमण्डलोज्ज्वलकरः रक्ताम्बराडम्बरः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवं मङ्गलम् यद्वृन्दावनसप्रदक्षिण नमस्काराभिषेकस्तुति ध्यानाराधनमृद्विलेपनमुखानेकोपचारान् सदा कारं कारमभिप्रयान्ति चतुरो लोकाः पुमर्तान् सदा श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवं मङ्गलम् वेदव्यासमुनीशमध्वयतिराट् टीकार्यव्याख्यामृतं ज्ञात्वा द्वैतमतं मलाहलासकमं त्यक्त्वा समाख्याप्ते संख्यावत्सुखधां दशोपनिषदां व्याख्यां समाख्यान् मुदा श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवं मङ्गलम् श्रीमद्वैष्णवलोकपालकगुरु श्रीमत्परिव्राट् भरुः शास्त्रे देवगुरु श्रितामरतरो प्रत्यूह गोत्रस्वरुः चेतोतीतशिरोस्तथादितवरो सत्सौख्य सम्पत्कुरुः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवं मङ्गलम् श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवं मङ्गलम् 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 यः सन्ध्यास्वनिशं गुरोर्वर्यपतिपते सन्मङ्गलस्याष्टकं सद्य पापहरं ससेविदुषां भक्त्यैव भावासितं भक्त्या भक्तिसुसम्पदं शुभपदं दीर्घायुरारोग्यकं कीर्तिं पुत्रकलत्रबान्धवस्मन्मूर्ति प्रयाति ध्रुवं श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवं मङ्गलम् श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवं मङ्गलम् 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 राजाधिराजगुरुसार्वगोविन्द मन्त्रालयनिवास गोविन्द तुङ्गातीरनिवास गोविन्द गोविन्द श्रीमन्मङ्गलास्मरणं पूर्णं श्रीकृष्णार्पणमस्तु नाहं कर्ता हरिकर्ता